ॐ नमो भगवते वासुदेवाय। अथ षड्विंशोऽध्यायः। श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्राकृतैर्गुणैः। ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनम् यदाहुर्वर्णयेतत्ते हृदयग्रन्थिभेदनम्। अनादिरात्मा पुरुषो निर्गुणः प्रकृतेः परः। प्रत्यग्धामा स्वयं ज्योतिर्विश्वं येन समन्वितम्। स एव प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः। यदृच्छैवो भगताम् अव्यपद्यदलीलयां गुणैर्विचित्रा सृजतीं सरूपाः प्रकृतिं प्रजाः। विलोक्य मुमुहे सद्यः स इह ज्ञानगुहयाम्। एवं पराभिध्यानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते। तदस्य संहृतिर्बन्धः पारतन्त्र्यं च तत्कृतं। भवत्यकर्तुरीशस्य साक्षिणो निर्वृतात्मनः। कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः। भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परम्। देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तम। ब्रूहि कारणयोरस्य सद् असच्च यथात्मकम्। श्रीभगवानुवाच यत्त्रिगुणमव्यक्तं नित्यं सदसदात्मकं। प्रधानं प्रकृतिं प्राहुर् अविशेषं विशेषवत्। पञ्चभिः पञ्चभिर्ब्रह्म चतुर्भिर्दशभिस्तथा। एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः। महाभूतानि पञ्चैव भूरापो अग्निर्मरुन्नभः। तन्मात्राणि च धावन्ति गन्धादीनि मतानि मे। इन्द्रियाणि दश श्रोत्रं त्वग्दृक्रसननासिकाः। वाक्करौ चरणौ मेट्रं पायुर्दशम उच्यते। मनो बुद्धिरहङ्कारः चित्तम् इत्यन्तरात्मकम्। चतुर्धा लक्ष्यते भेदो वृत्त्या लक्षणरूपया। एतावानेव संख्यातो ब्रह्मणः सगुणस्य। सन्निवेशो मया प्रोक्तो यः काल पञ्चविंशकः। प्रभावं पौरुषं प्राहुः कालमेके यथोभयम्। अहङ्कार विमूढस्य कर्तुः प्रकृतिमीयुषः। प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवी। चेष्टा यतः स भगवान् काल इत्युपलक्षितः। अन्तः पुरुषरूपेण कालरूपेण यो बहिः। समन्वेत्येष सत्त्वानां भगवान् आत्ममायया। दैवात् शुभितधर्मिण्यां स्वस्यां योनौ परः पुमान्। आदत्त वीर्यं सासूत महत्तत्त्वं हिरण्मयम्। विश्वम् आत्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः। स्वतेजसापि बद्धीव्रम् आत्मप्रस्वापनं तमः। यत् सत्त्वगुणं स्वच्छं शान्तं भगवतः पदम्। यदाहुर्वासुदेवाख्यं चित्तं तन्महदात्मकम्। स्वच्छत्वम् अविकारित्वं शान्तत्वम् इति चेतसः। वृत्तिभिर्लक्षणं प्रोक्तं यथापां प्रकृतिः परा। महत्तत्त्वात् विघुर्वाणात् भगवद्वीर्यसम्भवात्। क्रियाशक्तिरहङ्कारः त्रिविधः समपद्यत। वैकारिकस्तैजसश्च
तामसश्च यथो भवः मनसश्च इन्द्रियाणां च भूतानां महतामपि सहस्रशिरशं साक्षात् यमनन्दं प्रचक्षते संकर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयं कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं शान्तघोरविमूढत्वम् इति वा स्यात् अहङ्कृतेः वैकारिकात् विकुर्वाणान् मनस्तत्त्वम् अजायत यत्सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः यद्विदुर्हि अनिरुद्धाख्यं हृषिकाणामधीश्वरं शारदेन्दीवरश्यामं सम्राज्यं योगिभिः शनैः तैजसा तु विकुर्वाणाद् बुद्धितत्त्वम् अभूत्सति द्रव्यस्फुरणविज्ञानम् इन्द्रियाणाम् अनुग्रहः संशयोत विपर्यासो निश्चयस्मृतिरेव च स्वाप इत्युच्यते बुद्धेर्लक्षणं वृत्तितः पृथक् तैजसानिन्द्रियाण्येव क्रियाज्ञानविभागशः प्राणस्य हि क्रियाशक्तिर्बुद्धेर्विज्ञानशक्तिथा तामशाश्च विकुर्वाणाद् भगवद्वीर्यचोदितात् शब्दमात्रम् अभूत् तस्माद् नभश्रोत्रं तु शब्दकम् अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वमेव च तन्मात्रत्वं च नभसो लक्षणं कवयो विदुः भूतानां चित्रधातृत्वं बहिरन्तरमेव च प्राणेन्द्रिय आत्मधिष्ण्यत्वं नभसो वृत्तिलक्षणं नभसशब्दतन्मात्राद् कालगत्या विकुर्वतः स्पर्शो भवत् ततो वायुः त्वक्स्पर्शस्य च सङ्ग्रहः मृदुत्वं कठिनत्वं च शैत्यम् उष्णत्वमेव च एतत् स्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नभस्वतः चालनं व्यूहनं प्राप्तिर्नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणाम् आत्मत्वं वायो कर्माभिलक्षणम् वायोश्च स्पर्शतन्मात्राद् रूपं दैवेरितादभूत् समुत्थितं ततस्तेजः चक्षुरूपोपलम्बनं द्रव्याकृतित्वं गुणथा व्यक्तिसन्तात्वमेव च तेजस्त्वं तेजसः साध्वी रूपमात्रस्य वृत्तयः द्योतनं वचनं पानम् अदनं हिममर्थनं तेजसो वृत्तयस्त्वेताः शोषणं शुद्रुडेव च रूपमात्रात् विकुर्वाणाद् तेजसो दैवचोदितात् रसमात्रम् अभूत् तस्माद् अम्बो जिह्वा रसग्रहः कषायो मधुरस्तिक्तः कट्वं ल इति नैकथा भौतिकानां विकारेण रस एको विभिद्यते क्लेदनं पिण्डनं तृप्तिः प्राणनाभ्यायनोदनं तापापनोदो भूयः त्वम् अम्बसो वृत्तयस्त्विमाः रसमात्रात् विकुर्वाणाद् अम्बसो दैवचोदितात् गन्धमात्रम् अभूत् तस्माद् पृथ्वी घ्राणस्तु गन्धगः करम्बपूदी सौरभ्य शान्तोग्र आम्लादिभिः पृथक् द्रव्यावयववैषम्यात् गन्ध एको विभिद्यते भावनं ब्रह्मणस्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथ्वी वृत्तिलक्षणं नभो गुणविशेषोऽर्धो यस्य तच्छ्रोत्रमुच्यते वायोर्गुणविशेषोऽर्थो यस्य तत्स्पर्शनं विदुः तेजो गुणविशेषोऽर्थो यस्य तच्चक्षुरुच्यते अम्बो गुणविशेषोऽर्थो यस्य तद्रसनं विदुः भूमेर्गुणविशेषोऽर्थो यस्य सघ्राण उच्यते परस्य दृश्यते धर्मो
ह्यपरस्मिन् समन्वयात् अथो विशेषो भावानां भूमौ एवोपलक्ष्यते। एतान्यसंहत्य यथा महदादीनि सप्त वै कालकर्मगुणोपेदो जगदादिरुपाविशत् तदस्तेनानुविद्धेभ्यो युक्तेभ्यो अण्डम् अचेतनम् उत्थितं पुरुषो यस्माद् उदतिष्ठद् असौ विराट् एतदण्डं विशेषाख्यं क्रमवृद्धैर्दशोत्तरैः तोयादिभिः परिवृतं प्रदानेनावृतैर्बहिः यत्र लोकविधानोऽयं रूपं भगवतो हरेः हिरण्मयादण्डकोशाद् उत्थाय सलिलेशयात् तमाविश्य महादेवो बहुधा निर्बिभेदकम् निर्भित्यधास्य प्रथमं मुखं वाणी ततोऽभवत् वाण्या वह्निरतो नासे प्राणोतो घ्राणयेतयोः घ्राणात् वायुरभित्येताम् अक्षिणी चक्षुरेतयोः तस्मात् सूर्यो व्यभित्येताम् कर्णौ श्रोत्रं ततो दिशः निर्बिभेद विराजः त्वग्रोमश्मश्रुवादयस्ततः तदवोषधयश्चासन् शिष्णं निर्बिभिधे ततः रेदस्तस्माद् आप आसन् निरभित्यदवै गुतम् गुदात् अपानो अपानाश्च मृत्युर्लोकभयङ्करः हस्तौ च निरभित्येताम् बलं ताभ्यां ततस्वराट् पादौ च निरभित्येताम् गदिस्ताभ्यां ततो हरिः नाड्योऽस्य निरभित्यन्त ताभ्यो लोहितमापृतम् नद्यस्ततः समभवन् उदरं निरभित्यथ शुत्पिपासे ततस्याथाम् समुद्रस्तु एतयोरभूत् अथास्य हृदयं भिन्नं हृदयान्मनवुत्थितम् मनसश्चन्द्रमा जातो बुद्धिर्बुद्धेर्गिरां पतिः अहङ्कारस्ततो रुद्रः चित्तं चैद्यस्तथोऽभवत् एत ह्यभ्युत्थिता देवा नैवास्योतापनेशकन् पुनराविविशुकानि तमुत्थापयितुं क्रमात् वह्निर्वाचा मुखं भेजे नोदतिष्ठत् तथा विराट् घ्राणेन नासिके वायुर्नोदतिष्ठत् तथा विराट् अक्षिणी चक्षुषादित्यो नोदतिष्ठत् तथा विराट् श्रोत्रेण कर्णौ च दिशो नोदतिष्ठत् तथा विराट् त्वचं रोमभिरोषध्यो नोदतिष्ठत् तथा विराट् रेतसा शिष्णमापस्तु नोदतिष्ठत् तथा विराट् गुदं मृत्युरपानेन नोदतिष्ठत् तथा विराट् हस्ताविन्द्रो बलेनैव नोदतिष्ठत् तथा विराट् विष्णुर्गत्यैव चरणौ नोदतिष्ठत् तथा विराट् नाडीर्नद्यो लोहितेन नोदतिष्ठत् तथा विराट् क्षुद्रुभ्यामुदरं सिन्धुर्नोदतिष्ठत् तथा विराट् हृदयं मनसा चन्द्रो नोदतिष्ठत् तथा विराट् बुद्ध्या ब्रह्मा विहृदयं नोदतिष्ठत् तथा विराट् रुद्रोऽभिमत्या हृदयं नोदतिष्ठत् तथा विराट् चित्तेन हृदयं चैद्यः क्षेत्रज्ञः प्राविशत्यथा विराट् तथैव पुरुषः सलिलात् उदतिष्ठत् यथा प्रसुप्तं पुरुषं प्राणेन्द्रियमनोदियः प्रभवन्ति विनायेन नोत्थापयितुमोजसा तमस्मिन् प्रत्यगात्मानं धिया योगप्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत्। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः।